ॐ ॐ नमो भगवते वासुदेवाय। ॐ गङ्गणपतये नमः। श्रीदुर्गायै नमः। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियतः प्रणता स्मृताम्। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारुण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै तं नमः। ॐ श्री दुर्गायै नमः। ॐ श्री भगवती राजराजेश्वरी पराम्बिकायै नमः। ॐ सर्वे वै देवा देवीमुपतस्थुः कासित्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक् चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणावुभौ बिभर्मि अहमिन्द्राग्नि अहमश्विनावुभौ अहं सोमं त्वष्टारं पूषणं भगं ददामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्मदे सुप्राप्ये यजमानाय सन्वते अहं राष्ट्रे सङ्गमनि वसुनां चिकित्सि प्रथमा यज्ञियानाम् अहं शुभे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणं प्रपद्यामहेश्वरान्नासयित्री ते नमः। देवीं वाचमजनयन्त देवास्तां विश्वरूपः पशवो वदन्ति सा नो मन्द्रे समुर्जं दुहानादेनुर्वागस्मानुपशुष्टुतैतु कालरात्रिं ब्रह्मस्तूतां वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं दक्ष दुहितरं नमामः पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्या जनिष्ठ दक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाः सा मातरिश्वाब्रमिन्द्रः पुनर्गुहा शुकलमाया च गुरुचीशा विश्वमातादिविद्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद शोकं तरति। नमस्ते अस्तु भगवती भवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषेकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वदेवाः सोमपा असोमपाश्च सैषा यातु धाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा प्रजा सैषा सत्वरजस्तमांषि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यम् पापापहारिणीं देवीं मुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवाम् वियदीकारसंयुक्तं वितिहोत्रसमन्वितम् अरदेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः
वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितम् सूर्यो वामश्रोत्रबिन्दु संयुक्तश्चा तृतीयकः नारायणेन सम्मिश्रो वायुश्चादरयुक्ततः विच्चेन वार्णकोर्णः स्यान्महदानन्ददायकः ऋतुपुण्डरीकमध्यस्थां प्रातः सूर्यः समप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अग्नेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जन्मं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अग्नेया नन्ता लक्ष्या जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदम् अथर्वशीर्षं योदिते स पञ्चाथर्वशीर्ष जपफलमाप्नोति इदम् अथर्वशीर्षम् अज्ञात्वा योर्चां स्थापयति शतलक्षं विदत्वापि सोर्चां सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरुश्चर्या विधिः स्मृतः दशवारं पठेद्यस्तुः सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्यः प्रसादतः सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमास्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत् श्रीदेव्य अथर्वशीर्षं श्रीदुर्गार्पणमस्तु जय दुर्गे शिवदुर्गे शिवदुर्गे सोम बोलिए श्री जगदम्बिका मात की जय।